अविरलशब्दगनौघ प्रक्षालितसकलभूतलमलकलङ्का मुनिभिरुपासिततीर्था सरस्वती हरतु नो दुरितान्। श्रीगुरुभ्यो नमः। इदानीं प्रतिभाविषये किञ्चित् प्रतिपाद्यते। तत्र काव्यस्य कारणं किम् इति विषये साहित्यसम्प्रदाये भूयांसि मतानि विलसन्ति। नितरां प्रतितः अयं विषयः वर्तते यत् काव्यस्य कारणं किम्। तत्र सर्वेषु mateषु विशिष्टं स्थानं भजते पण्डितराजीयं मतं। किं पण्डितराजीयं मतं काव्यस्य कारणविषये इति अस्माभिः किञ्चित् विवेच्यते। तत्र च काव्यस्य कारणविषयस्य प्रतिपादनात् प्राक् अवगन्तव्यं वर्तते काव्यस्य लक्षणं किम् इति। यदि काव्यस्य लक्षणं ज्ञायते तदानीमेव काव्यस्य कारणं वक्तव्यं। तर्हि किं प्रतिपादितं काव्यस्य लक्षणविषये पण्डितराजेन इति चेत् रमणीयार्थप्रतिपादकशब्दः काव्यं। काव्यं नाम शब्दः। कीदृशः शब्दः अत्र अपेक्षितः इति चेत् प्रतिपादकः शब्दः। कस्य? रमणीयार्थस्य प्रतिपादकः। रमणीयश्चासौ अर्थः रमणीयार्थः भवति। तस्य च प्रतिपादकः यः शब्दः भवति तदेव काव्यं वर्तते इति पण्डितराजीयं मतं। तादृशस्य काव्यस्य उत्पत्तौ किं कारणम् इति चेत् उक्तं पण्डितराजेन तस्य च कारणं कविगता केवला प्रतिभा। तस्य नाम काव्यस्य कारणं कविगता केवला प्रतिभा। कविगता इति शब्दः। कवि इति शब्देन कवेः आत्मा इत्येव अर्थः स्वीकर्तव्यः। यतोहि प्रतिभा कविशरीरनिष्ठा न भवति, अपि तु कव्यात्मानिष्ठा एव वर्तते। अतएव कवेः आत्मा इत्येव अर्थः स्वीकर्तव्यं वर्तते। अनन्तरं गता, कविगता नाम कविनिष्ठा। परन्तु केन सम्बन्धेन कविनिष्ठा वर्तते सा प्रतिभा इति चेत् समवायसम्बन्धेन। अतएव कविसमवेता इत्येव अर्थः स्वीकर्तव्यः। तदानीं समवायसम्बन्धेन कविनिष्ठा कवेः आत्मनि प्रतिभा वर्तते। अनन्तरं केवला प्रतिभा। केवला प्रतिभा कारणं वर्तते काव्यं प्रति। तर्हि केवला इति शब्देन कस्य निराकरणं कृतम् इति चेत् कैश्चित् उच्यते व्युत्पत्त्यभ्यासयोः कारणत्वं निराकृतं केवलेति शब्देन। परन्तु तथा न वक्तव्यं। यतोहि पण्डितराजजगन्नाथेन व्युत्पत्त्यभ्यासयोः अपि काव्यं प्रति कारणत्वम् अङ्गीकृतं। वस्तुतः साक्षात् कारणत्वं नोररीकृतम् इति तु अस्माभिः स्वीक्रियते, परन्तु परम्परया कारणत्वं तु उक्तमेव। तर्हि किं वक्तव्यम् इति चेत् अदृष्टव्युत्पत्त्यभ्यासानां साक्षात् कारणत्वं निराकृतं केवलेति शब्देन इत्येव अभ्युपगन्तव्यं वर्तते। अनन्तरं च प्रतिभा। इदानीं प्रतिभा एव काव्यस्य कारणं वर्तते इति अस्माभिः अभ्युपगतं। सा च प्रतिभा समवायसम्बन्धेन कवेः आत्मनि वर्तते इत्यपि अस्माभिः पठितम्। इदानीं प्रतिभापदार्थः कः इति शङ्कायाम् आह पण्डितराजः। सा च काव्यघटनानुकूलशब्दार्थोपस्थितिः प्रतिभा। तत्र आशयः कः अस्ति इति चेत् काव्यं नाम कविकर्म। कविकर्म काव्यं। तस्य च लक्षणमपि प्रतिपादितं। रमणीयार्थप्रतिपादकशब्दः काव्यं। तस्य च काव्यस्य घटना नाम रचना। काव्यरचना तस्याः काव्यरचनायाः अनुकूलस्य नाम जनकस्य शब्दार्थोभयस्य उपस्थितिरेव प्रतिभा। तत्र प्रतिभा नाम उपस्थितिः। उपस्थितिशब्दस्य वस्तुतः नैयायिकवासनया स्मृतिरूपे अर्थे व्यवहारः क्रियते। तथापि अत्र उपस्थितिशब्दस्य स्मृतिरूपः अर्थः न स्वीकर्तव्यः। किमर्थम् इति चेत् यतोहि अस्माकं या प्रतिभा वर्तते सा च प्रतिभा काव्यकारिणी भूता या प्रतिभा वर्तते सा प्रतिभा नवनवोन्मेषशालिनी वर्तते।
कोशे प्रमाणितम् अपि वर्तते प्रज्ञा नवोन्मेषशालिनी प्रतिभा मता इति। तत्र प्रतिभा कीदृशी इति चेत् नवोन्मेषशालिनी प्रतिभा वर्तते, परन्तु स्मृतौ नवोन्मेषशालित्वा सम्भवः वर्तते। तत्र नवोन्मेषशालित्वं न सम्भवः वर्तते। किमर्थम् इति चेत् यतोहि स्मृतिस्तु संस्कारजन्या वर्तते, तत्र च संस्कारः अपि अनुभवजन्यः वर्तते। स्मृतौ किमपि नूतनं न वर्तते, अपि तु यत् प्राक् अस्माभिः अनुभवीकृतः तस्यैव तत्र ज्ञानं भवति। अत एव स्मृतिरूपः अर्थः उपस्थितिशब्दस्य न कर्तव्यः। तदानीं कः अर्थः इति चेत् बुद्धिरेव अर्थः कर्तव्यः। सा च बुद्धिः अन्तःकरणतत्त्वरूपा वर्तते। सांख्यमतानुसारेण बुद्धिरूपः पदार्थः अत्र अवगन्तव्यः। यदा नैयायिकरीत्या चलामश्चेत् इदानीम् उपस्थितिशब्दस्य मानसप्रत्यक्षम् इत्येव अर्थः स्वीकर्तव्यः। तदानीं काव्यरचनायाः शब्द अनुकूलस्य शब्दार्थोभयस्य यत् मानसप्रत्यक्षं भवति तदेव प्रतिभा वर्तते इति अस्माभिः अवगन्तव्यम्। इदानीं किम् अस्ति इति चेत् कार्यकारणयोः समानाधिकरण्यं वक्तव्यं। नाम यथा धूमवन्ययोः कार्यकारणत्वं वस्तुतः स्वीकृतं वर्तते। तत्र अन्यत्र कुत्रचित् धूमः दृष्टः, अन्यत्र कुत्रचित् वह्निपदार्थस्य अनुमानं कृतं, तथा न कर्तव्यम्। एकस्मिन् एव पक्षे धूमवन्ययोः समानाधिकरण्यं वक्तव्यं। तथैव समवायसम्बन्धेन प्रतिभा तु कवेः आत्मनि वर्तते इति प्रतिपादितमेव, परन्तु काव्यं तु शब्दः वर्तते। इदानीमेव प्रतिपादितं शब्दः काव्यं। काव्यं नाम कः पदार्थः इति चेत् शब्दः काव्यम् इति, परन्तु शब्दसमवायी आकाशः वर्तते। शब्दस्तु समवायसम्बन्धेन आकाशे वर्तते, न च कवेः आत्मनि। तर्हि केन सम्बन्धेन अत्र कार्यतावच्छेदकसम्बन्धः कः इति वक्तव्यं। कारणतावच्छेदकसम्बन्धस्तु कः वर्तते इति चेत् समवायसम्बन्धः इति प्रतिपादितं, परन्तु कारणतावच्छेदकसम्बन्धः स्वानुकूलकृतिमत्वाख्यः सम्बन्धः वर्तते। तत्र अस्य सम्बन्धस्य तात्पर्यं किम् इति चेत् स्वं नाम काव्यं, तस्य अनुकूला नाम जनिका, काव्यजनिका या कृतिः वर्तते नाम यत्नः वर्तते, तद्वान् कवेः आत्मा अस्ति इति कृत्वा स्वानुकूलकृतिमत्वाख्यसम्बन्धेन कवेः आत्मनि काव्यं वर्तते। अत एव कारणतावच्छेदकसम्बन्धः समवायसम्बन्धः, कार्यतावच्छेदकसम्बन्धः, स्वानुकूलकृतिमत्वाख्यसम्बन्धः इति सम्बन्धद्वयं स्वीकृत्य कवेः आत्मनि प्रतिभापि अस्ति, काव्यम् अपि अस्ति इति समानाधिकरण्यं सञ्जातं। सामानाधिकरण्यस्य सत्वात् कवेः आत्मनि सोपपन्नः कार्यकारणभावः। कार्यं किं? काव्यं। कारणं किं? प्रतिभा इति। प्रतिभायाः स्वरूपम् अपि किञ्चित् प्रतिपादितम्। इदानीं कारणतावच्छेदकं वक्तव्यं। काव्यघटनानुकूलशब्दार्थोपस्थितित्वम् इति तु कारणतावच्छेदकं तथा न वक्तुं शक्यते, अन्योन्याश्रयदोषसत्वात्। कारणतावच्छेदककुक्षौ काव्यरूपशब्दस्य निवेशात्। यतोहि काव्यस्य कारणं काव्यघटनानुकूलशब्दार्थोपस्थितिः इति स्वीक्रियमाणे तु काव्यस्य ज्ञानम् उपस्थित्यधीनं वर्तते, परन्तु उपस्थितिपदार्थः कः इति चेत् उपस्थितिज्ञानम् अपि काव्यज्ञानाधीनं वर्तते, यतोहि तत्र काव्यपदार्थः निवेशितः। अत एव काव्यघटनानुकूलशब्दार्थोपस्थितित्वं कारणतावच्छेदकतया स्वीकर्तुं न शक्यते। तर्हि प्रतिभात्वमेव कारणतावच्छेदकं वर्तते इति अस्माभिः स्वीकर्तव्यम्। इदानीं कारणतावच्छेदकं प्रतिभात्वं यद्वर्तते तद् केन प्रमाणेन सिद्धं वर्तते इति काचित् शङ्का वर्तते। तर्हि अनुमानमेव शरणम् इति वक्तव्यं। किमर्थम् इति चेत् प्रत्यक्षाभावात् एव अनुमानं कर्तव्यं। यदि प्रत्यक्षप्रमाणेन कस्यचित् पदार्थस्य उपलब्धिः तदनन्तरं तस्यैव
पदार्थस्य अनुमानमपि न कर्तव्यम् इति सामान्यनियमः। यदि अत्र प्रत्यक्षप्रमाणेन प्रतिभात्वं पदार्थः न सिद्धः तदानीम् अनुमानं कर्तव्यं। परन्तु अनुगत एकाकारप्रतीत्यभावात् अत्र प्रतिभात्वस्य प्रत्यक्षज्ञानत्वं न सम्भवति, तर्हि अनुमानमेव कर्तव्यम्। अनुमानाकारः कीदृशः इति चेत् काव्यनिष्ठकार्यता निरूपिता प्रतिभानिष्ठकारणता किंचित् धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठकार्यता निरूपित दण्डनिष्ठकारणतावत् इति अनुमानम् अस्माभिः स्वीकृतम्। अत्र अनुमानस्य तात्पर्यं किम् इति चेत् प्रतिभानिष्ठा या कारणता वर्तते सा कारणता किंचित् धर्मावच्छिन्ना वर्तते, नाम केनचित् धर्मेण तत् कारणत्वम् अवच्छिद्यते। कारणतात्वात् या कारणता वर्तते सा कारणता किंचित् धर्मावच्छिन्ना वर्तते इति सामान्यनियमः वर्तते। तदनन्तरम् उदाहरणम् अपि दत्तं घटनिष्ठकार्यता निरूपित दण्डनिष्ठकारणतावत्। दण्डनिष्ठा कारणता या वर्तते सापि केनचित् धर्मेण अवच्छिद्यते, तत्र तु दण्डत्वम् एव धर्मः वर्तते। इदानीं कः धर्मः इति चेत् प्रतिभात्वमेव धर्मः। पुनश्च सिद्ध्यतस्तस्य च धर्मस्य जातित्वे लाघवम् इति प्रतिभात्वस्य जातित्वमेव अङ्गीकर्तव्यम्। इदानीं कारणतावच्छेदकं किं सञ्जातम् इति चेत् प्रतिभात्वमेव। अपि च काव्यघटनानुकूलशब्दार्थोपस्थितिः प्रतिभा, तर्हि प्रतिभायाः लक्षणं वर्तते काव्यघटनानुकूलशब्दार्थोपस्थितिः, तथापि वक्तुं न शक्यते, यतोहि परिचयाय एव काव्यघटनानुकूलशब्दार्थोपस्थितिः प्रतिभा इत्येव प्रतिपादितं। परन्तु लक्षणं किम् इति चेत् प्रतिभात्ववत्वमेव प्रतिभात्वम् इत्येव प्रतिभायाः लक्षणम् अस्माभिः स्वीकर्तव्यं वर्तते। अपि च कारणतावच्छेदकं किम् उक्तम् इति चेत् प्रतिभात्वमेव कारणतावच्छेदकम् अस्ति।